सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीमाधवायै नमः। इति श्रीमद्भागवत महापुराणं नवमस्कन्धः अथ त्रयोविंशोऽध्यायः। श्रीशुक उवाच अनो सभा नरश्चक्षुः परोक्षश्च त्रयः सुताः सभा नरात् कालनरः सृञ्जयस्तत्सुतस्ततः जनमेजयस्तस्य पुत्रो महाशीलो महामनाः उशीनरस्तितिक्षुश्च महामनसात्मजौ शिबिर्वनः शमिर्दक्षः चत्वारोऽशीनरात्मजाः वृषादर्भः सुवीरश्च मद्रः कैकेयात्मजाः शिबेश्चत्वार एवासन् तितिक्षोश्च रुषधृतः ततो हेमोतसुतपा बलिर्सुतपसोऽभवत् अङ्गवङ्गकलिङ्गाद्याः सुह्मपुण्ड्रान्ध्रसंहिताः जज्ञिरे दीर्घतमसो बलेः क्षेत्रे महीक्षितः चक्रोरस्वनाम्ना विषयान् षडिमान् प्राच्यकांश्च ते कनपानोऽङ्गतो जज्ञे तस्माद्धिविरतस्ततः सुतो धर्मरतो यस्य जज्ञे चित्ररतो प्रजाः रोमपाद इति ख्यातः तस्मै दशरथः सखा शान्तां स्वकन्यां प्रायच्छत् ऋष्यशृङ्ग उवाहतां देवे वर्षति यं रामाः आनिन्युर्हरिणीसुतं नाट्यसङ्गीतवादित्रैः विभ्रमालिङ्गनार्हणैः स तु राज्ञो नपत्न्यस्य निरूप्ये श्रीमरुत्वतः प्रजामदा दशरथो येन लेभे प्रजाः प्रजाः चतुरङ्गो रोमपादात् पृथुलाक्षस्तु तत्सुतः बृहद्रथो बृहत्कर्मा बृहद्भानुश्च तत्सुताः आद्यात् बृहन्मनास्तस्मात् जयद्रथ उदाहृतः विजयस्तस्य सम्बुद्ध्यां ततो धृतिरजायत ततो धृतव्रतस्तस्य सत्कर्माधिरतस्ततः योऽसौ गङ्गातटे क्रीडन् मञ्जूषान्तर्गतं शिशुं कुन्त्यापविद्धं कानीनम् अनपत्यो अकरोत् सुतं वृषसेन सुतस्तस्य कर्णस्य जगति पतेः द्रुह्योश्च तनयो बभ्रुः सेतुस्तस्यात्मजस्ततः आरब्धस्तस्य गान्धारः तस्य धर्मस्ततो धृतः धृतस्य दुर्मनास्तस्मात् प्रचेताः प्राचेतसं शतम् म्लेच्छाधिपतयो भुवन् उदीचिं दिशमाश्रिताः तुर्वसोश्च सुतो वह्निः वह्नेर्भर्गोत भानुमान् त्रिभानुस्तत्सुतोऽस्यापि करन्दमवुदारदीः मरुतस्तत्सुतो पुत्रः पुत्रं पौरवम् अन्वभूते दुष्यन्तस्य पुनर्भेजे स्वं वंशं राज्यकामुकः ययातिर्ज्येष्ठपुत्रस्य यदोर्वंशं नरर्षभ वर्णयामि महापुण्यं सर्वपापहरं नृणां यदोर्वंशं नरः श्रुत्वा सर्वपापैः प्रमुच्यते यत्रावतीर्णो भगवान् परमात्मा नराकृतिः यदो सहस्रजित्रोष्टाः नलो रिपुरिति श्रुताः चत्वारसूनवस्तत्र शतजित् प्रथमात्मजः महाहयो वेणुहयो हैहयश्चेति तत्सुताः धर्मस्तु हैहयसुतो नेत्रकुन्तेः पिता ततः सोहञ्जिरभवत्कुन्तेः महिष्मान् भद्रसेनकः दुर्मदो भद्रसेनस्य
दनककृतवीर्यसूः कृताग्निर्कृतवर्मा च कृतौजा धनकात्मजाः अर्जुनकृतवीर्यस्य सप्तद्वीपेश्वरो अभवत् दत्तात्रेयाद्धरेरंशात् प्राप्तयोगमहागुणः नूनं कार्तवीर्यस्य गतिं यास्यन्ति पार्थिवाः यज्ञदानतपोयोग श्रुतवीर्यजयादिभिः 85,000 ह्यव्याहतबलसमाः अनष्टवित्तस्मरणो बुभुजे अक्षय्य षड्वसो तस्य पुत्रसहस्रेषु पञ्चैवोर्वरिता मृधे जयध्वजशूरसेनो वृषभो मधुरोर्जितः जयध्वजात्तालजङ्गः तस्य पुत्रशतं त्वभूत् क्षत्रं यत्तालजङ्गाख्यम् और्वतेजोपसंहृतं तेषां ज्येष्ठो वीतिहोत्रो वृष्णिपुत्रो मधो स्मृतः तस्या पुत्रशतं त्वासीद् वृष्णिज्येष्ठं यतः कुलं माधवा वृष्णयो राजन् यादवाश्चेति संहिताः यद्पुत्रस्य चक्रोष्टोः पुत्रो वृजिनवांस्ततः श्वाहिस्ततो ऋषे कुर्वै तस्य चित्ररथस्ततः शशबिन्दुर्महायोगी महाभोजो महानभूत् 14 महारत्नः चक्रवर्त्यपराजितः तस्य पत्नी सहस्राणां दशानां सुमहायशाः 10,00,000 पुत्राणां तास्वजीजनत् तेषां तु षट्प्रधानानां पृथुश्रवसात्मजः धर्मो नामोषणा तस्य हयमेधशतस्य याट् तत्सुतो रुचकस्तस्य 50 शृणु पुरुजित् रुक्मरुक्मेषु पृथुज्यामगसंहिताः ज्यामकस्वप्रजोऽप्यन्यां भार्यां शैभ्यापतिर्भयात् नाविन्दच्छत्रुभवनाद् भोज्यां कन्यामहारशीत् रतस्तां तां निरीक्ष्याः शैभ्यापतिममर्षिता केयं कुहकमत्स्थानं रतम् आरोपितेति वै स्नुषा तवेत्यभिहिते स्मयन्ती पतिमब्रवीत् अहं वन्द्या सपत्नी च स्नुषा मे युज्यते कथं जनयिष्यसि यं राज्ञी तस्येयम् उपयुज्यते अन्वमोदन्त तद्विश्वे देवाः पितर एव च शैभ्या गर्भमधात् काले कुमारं सुषुवे शुभं सविदर्प इति प्रोक्तः उपयेमे स्नुषां सतीम्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे यदुवंशानुवर्णने 23 सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीमाधवायै नमः। इति श्रीमद्भागवत महापुराणं नवमस्कन्धः अथ 24 श्रीशुक उवाच तस्यां विदर्भो जनयत् पुत्रौ नाम्ना कुशक्रतौ तृतीयं रोमपादं च विदर्भकुलनन्दनं रोमपादसुतो बभ्रोः कृतिरजायत उशिकस्तत्सुतस्तस्मात् चेदिश्चैद्याधयो नृप क्रतस्य कुन्तिः पुत्रो बोध दृष्टिस्तस्यात् निर्वृतिः ततो दशार्हो नाम्नाभूत् तस्य व्योमसुतस्ततः जीमूतो विकृतिस्तस्य
यस्य भीमरथसुतः ततो नवरथः पुत्रो जातो दशरथस्ततः करम्बिः शकुनिः पुत्रो देवरातस्ततात्मजः देवक्षत्रस्ततस्तस्य मधुः कुर्वशाधनुः पुरुहोत्रस्त्वनोः पुत्रः तस्यायुः सात्वतस्ततः भजमानो भजिर्दिव्यो वृष्णिर्देवावृधोन्दकः सात्वतस्य सुता सप्त महाभोजश्च मारिष भजमानस्य निम्लोचिः किङ्किनो दृष्टिर्येव च एकस्यामात्मजाः पत्न्याम् अन्यस्यां च त्रयः सुताः शताजित् च सहस्राजित् अयुताजित् इति प्रभो बभ्रुर्देवावृधसुतः तयोर्श्लोकौ पठन्त्यमो यतैव शृणुमो दूरात् सम्पश्यामस्ततान्तिकात् बभ्रुश्रेष्ठो मनुष्याणां देवैर्देवावृधः समः पुरुषाः पञ्चषष्टिश्च षट्सहस्राणि चाष्ट च ये अमृतत्वम् अनुप्राप्ता बभ्रोर्देवावृधादपि महाभोजोऽपि धर्मात्मा भोजा संस्तधन्वये वृष्णिः सुमित्रः पुत्रो बुद्ध युधाजिच्च परन्तप शिनिस्तस्यानमित्रश्च निम्नो बोधनमित्रतः सत्राजितः प्रसेनश्च निम्नस्याप्यासतो सुतौ अनमित्रसुतो योन्यः शिनिस्तस्यात् सत्यकः युयुधानः सात्यकेर्वै जयस्तस्य कुनिस्ततः युगन्धरो अनमित्रस्य वृष्णिः पुत्रो अपरस्ततः स्वपल्कश्चित्ररथश्च गान्धिन्यां च श्वपल्कतः अक्रूरप्रमुखासन् पुत्रा द्वादश विश्रुताः आसङ्गसारमेयश्च मृदुरो मृदुविद्गिरिः धर्मवृद्धः सुकर्मा च क्षेत्रोपेक्षो अरिमर्दनः शत्रुघ्नो गन्धमादश्च प्रतिबाहुश्च द्वादश तेषां स्वसा सुचिराख्या त्वावक्रूरसुतावपि देववान्वुपदेवश्च तथा चित्ररथात्मजाः पृथुर्विदुरदाद्याश्च बहवो वृष्णिनन्दनाः कुकुरो भजमानश्च शुचिः कम्बलपरिहिषः कुकुरस्य सुतो वह्निः विलोमातनयस्ततः कपोतरो मातस्यानुः सखायस्य च तुम्बुरुः अन्धको दुन्दुभिस्तस्माद् अरिद्योतः पुनर्वसुः तस्याहुकश्चाहुकी च कन्या चैवाहुकात्मजौ देवकश्चोग्रसेनश्च चत्वारो देवकात्मजाः देववान्वुपदेवश्च सुदेवो देववर्धनः तेषां स्वसारः सप्तासन् धृतदेवादयो नृप शान्तिदेवोपदेवा च श्रीदेवा देवरक्षिता सगदेवा देवकी च वसुदेव उवाहताः कंसस्सुनामान्यग्रोधः कङ्कशङ्कुसुहुस्तथा राष्ट्रपालोत सृष्टिश्च तुष्टिमानौग्रसेनयः कंसा कंसवती कङ्का शूरभूराष्ट्रपालिका उग्रसेन दुहितारो वसुदेवानुजस्त्रियः शूरो विदूरताधासीद् भजमानः सुतस्ततः शिनिस्तस्मात् स्वयं भोजो हृदीकस्तत्सुतो मतः देवबाहुः शतधनुः कृतवर्मीति तत्सुताः देवमीडस्य शूरस्य मारिषा नाम पत्न्यभूत्
तस्यां स जनयामास दशपुत्रान् कल्मषान् वसुदेवं देवभागं देवश्रवसमानकं सृञ्जयं श्यामकं कङ्कं शमीकं वत्सकं वृकं देवदुन्दुभयोन्नेदुः आनकायस्य जन्मनि वसुदेवं हरेस्तानं वदन्त्यानकदुन्दुभिं पृता च श्रुतदेवा च श्रुतकीर्तिः श्रुतश्रवाः राजादिदेवी चैतेषां भगिन्यः पञ्चकन्यकाः कुन्ते सख्युः पिता शूरो ह्यपुत्रस्य प्रतामदात् सापदुर्वाससो विद्यां देवहूतिं प्रतोषितात् तस्या वीर्यपरीक्षार्थम् आजुहावरविं शुचिं तदैवोपागतं देवं वीक्ष्य विस्मितमानसा प्रत्ययार्थं प्रयुक्तामि याहि देव क्षमस्व मे अमोघं दर्शनं देवी आदित्से त्वयि चात्मजं यो निर्यता न दुष्येत कर्ताहं ते सुमध्यमे इति तस्यां साधाय गर्भं सूर्यो दिवं गतः सद्यः कुमारसंजज्ञे द्वितीय इव भास्करः तं सात्यजन्नधीतो ये कृच्छ्राल्लोकस्य बिभ्यति प्रपितामहस्ताम्बुवाह पाण्डुर्वै सत्यविक्रमः श्रुतदेवां तु कारुषो वृद्धशर्मा समग्रहीत् यस्यामभूद्दन्तवक्त्र ऋषिशप्तोद्धिते सुतः कैकेयो दृष्टकेतुश्च श्रुतकीर्तिमविन्दत सन्तर्धनादयस्तस्य पञ्चासन् कैकयाः सुताः राजादिदेव्यामावन्त्यो जयसेनो जनिष्ठः दमघोषश्चेदिराजः श्रुतश्रवसमग्रहीत् शिशुपालः सुतस्तस्याः कथितस्तस्य सम्भवः देवभागस्य कंसायां चित्रकेतुबृहद्बलो कंसवत्यां देवश्रवसः सुवीरयिषुमांस्तथा कङ्कायामानका जातः सत्यजित्पुरुजित् तथा सृञ्जयो राष्ट्रपाल्यां च वृषदुर्मर्शनादिकान् हरिकेशहिरण्याक्षो शूरभूम्यां च श्यामकः मिश्रकेश्यामप्सरसि वृकाधीन् वत्सकस्तथा तक्षपुष्करशालाधीन् दुर्वाक्ष्यां वृकाधदे सुमित्रार्जुनपालाधीन् शमीका तु सुधामिनी कङ्कश्च कर्णिकायां वै ऋतधामजयावपि पौरवीरोहिणी भद्रा मदिरारोचनायला देवकी प्रमुखासन् पत्न्य आनकदुन्दुभेः बलं गदं सारणं च दुर्मदं विपुलं ध्रुवं वसुदेवस्तु रोहिण्यां कृताधीन् उदपादयत् सुभद्रो भद्रवाहश्च दुर्मदो भद्र एव च पौरव्यास्तनया ह्येति भूताद्या द्वादशाभवन् नन्दोपनन्दकृतक शूराध्या मदिरात्मजाः कौसल्या केशिनं त्वेकम् असूतकुलनन्दनं रोचनायामतो जाता हस्तहेमाङ्गदादयः इळायामुरुवल्काधीन् यदुमुख्यानजीजनत् विपृष्टो धृतदेवायां एकानकदुन्दुभेः शान्तिदेवात्मजा राजन् श्रमप्रतिश्रुतादयः राजानः कल्पवर्षाढ्या उपदेवासुतादश वसुहंससुवंशाढ्याः श्रीदेवायास्तु षट्सुताः देवरक्षितया लब्ध्वा नवचात्रगदादयः वसुदेवसुतानष्टौ आददे सह देवयां
पुरुविश्रुतमुख्यांस्तु साक्षाद् धर्मो वसून्यिव वसुदेवस्तु देवक्याम् अष्टपुत्रान् अजीजनते कीर्तिमन्तं सुषेणं च भद्रसेनम् उदारधीः ऋजुं सम्वर्धनं भद्रं सङ्कर्षणं महेश्वरम् अष्टमस्तु तयोरासीत् स्वयमेव हरिः किल सुभद्रा च महाभागा तव राजन् पितामही यदा यदेह धर्मस्य क्षयो वृद्धिश्च पाप्मनः तथा तु भगवान् ईश आत्मानं सृजते हरिः न हि यस्य जन्मनो हेतुः कर्मणो वान्महीपते आत्ममायां विनीशस्य परस्य द्रष्टुरात्मनः यन्माया चेष्टितं पुंसः स्थित्युत्पत्त्यव्ययाय हि अनुग्रहस्तन्निवृद्धेः आत्मलाभाय चेष्यते अक्षौहिणीनां पतिभिः असुरैर्नृपलाञ्छनैः भुव आक्रम्यमानाय अभाराय कृतोद्यमः कर्माण्यपरिमेयानि मनसापि सुरेश्वरैः सह सङ्कर्षणश्चक्रे भगवान् मधुसूदनः कलो जनिष्यमानानां दुःखशोकतमोनुधम् अनुग्रहाय भक्तानां सुपुण्यं व्यतनोति यशः यस्मिन् सत्कर्णपीयूषे यशस्तीर्थवरे सकृत् श्रोत्राञ्जलिर्वुपस्पृश्य धनुते कर्मवासनां भोजवृष्ण्यन्दकमधुसूरसेनदशार्हकैः श्लाघनीये हितशश्वत् कुरु सृञ्जय पाण्डुभिः स्निग्धस्मितेक्षितोद्धारैः वाक्ये विक्रमलीलया नृलोकं रमयामास मूर्ध्या सर्वाङ्गरं यया यस्याननं मकरकुण्डलचारुकर्णभ्राजत्कपोल सुभगं सविलासहासं नित्योत्सवं नत्तत्रिभुर्दृशिभिर्पिबन्ध्यो नार्यो नराश्च मुदिताः कुपिता निमेष जातो गतः पितृगृहाद् व्रजमेदितार्तो हत्वा रिपून् सुतशतानि कृतोरुधारः उत्पाद्यतेषु पुरुषः क्रतुभिः समीजे आत्मानमात्मनिगमं प्रत्यञ्जनेषु प्रज्ञा स वै गुरुभरं क्षपयन् कुरूणाम् अन्तः समुत्तकलिना युधि भूपचम्बः दृष्ट्या विधूय विजये जयमुद्विघोष्य प्रोच्योद्धवाया च परं समगात स्वधाम। ॐ इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां नवमस्कन्धे श्रीसूर्यसोम वंशानुकीर्तने यद्वंशानुकीर्तनं नाम चतुर्विंशोऽध्यायः इति नवमस्कन्धः समाप्तः। हरिः ओं तत्सत्।